శ్రీవారి కళ్యాణ ఉత్సవం.
గోవింద శ్రీ వెంకటేశ గోవింద నారాయణ శ్రీ గోవింద మాధవ శ్రీ గోవింద శ్రీనివాస గోవింద భక్తవత్సల గోవింద భాగవత ప్రియ గోవింద గోవింద హరి గోవింద గోకులనందన గోవింద గోకులనందన గోవింద గోకులనందన గోవింద వెంకటరమణ గోవింద సంకటహరణ గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద. కళ్యాణోత్సవ భక్తులందరూ కూడా అర్చక స్వామి చెప్తున్నట్టుగా కళ్యాణ సంకల్పాన్ని భక్తిగా అనుసరించి చెప్పండి. ఓం నమో వెంకటేశాయ. కళ్యాణోత్సవానికి కానీ పేరు నమోదు చేయించుకున్నటువంటి గృహస్థులు మరియు ప్రత్యక్ష మాధ్యమంలో వీక్షిస్తున్నటువంటి గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పవలసిందిగా కోరుతున్నా. శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే
अस्मिन् वर्तमाने व्यावहारिक श्री आदिवराह क्षेत्रे वेंकटाचले अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीभूमि नीला समेतस्य श्री श्रीनिवास स्वामिनः कल्याणोत्सवं कर्मांगं मम గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. सह कुटुंबानां सह परिवाराणां सह बांधवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणां अभिवृद्ध्यर्थं उत्तरोत्तर कैंकर्याणां अभिवृद्ध्यर्थं श्री श्रीनिवास स्वामी करुणा कटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थं लोकक्षेमार्थं कल्याणोत्सवम् आचार्यमुखेन अहंकारयिष्ये. सर्वं श्रीनिवासार्पणमस्तु. हरि ओम. ओम नमः ससे नमः सरस्वते नमः सखीनां ब्रगानां चक्षुषे नमो दिवै नमः पृथिव्यै सप्रभां मे गोपाय एत्सभ्यः सवासः ताळिन्द्रियावतः कुरु सर्वमायुर्वासदां सर्वेभ्यः श्रीवैष्णवेभ्यो नमः. शुक्लां वरधरं विष्णुं सुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ति. यस्यद्रदवक्त्राद्याः पार्षद्याः परषदं विघ्नं निघ्नन्ति सततं विश्वक्सेनन्दमाश्रे. श्रौतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः. पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्णवं. प्राणानायम्य ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. देवो मा पूज्योतिरसां तं ब्रह्म भूर्भुवस्वरम् अस्यां शोधोऽस्ते देवस्योतो नारायणस्य श्रियःपदेवशोत्तमस्य श्रीभुवनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्तण्डिलपरिपरिस्ना सर्ववृत्तन्द्रवशुद्धं शान्तत्वं स पुण्यावाचकर्मकरिष्यन् आदौ निर्विघ्नं समाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये. ओं धारा सप्तश्रमांशेषु सरस्वरस्वरूर्देषु अपोभिरण्णन् प्रतिपादिष्ये गुणामृतं सर्गं शर्म इदमापस्वा शुतमा शान्ता शान्तमा शुभा शुतमा पूता पूतमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृतां तरसाः पूता ब्रह्म पवित्रेण पूता सूर्यसरस्वैः आपो वायुं सर्वं विश्वा भूतान्यवः प्राणावाप पशुवापो नमापां सम्राडाप विराडाप स्वराडाप छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्याप सत्यमाप सर्वादिवदापो भूर्भुवस्वरापोम्. अस्मिन् कुम्भे गंगा सरित्रावाहयामि. एतेषु संवरणे सहस्रमज्ञाः पाठाभिधाः पुत्र तेभ्यो नृस्वतोदविष्णुर्श्वे देवां चन्द्रमतस्वस्या वरुणमावाहयामि. प्रेयसमावाहयामि. रक्ताम्बरधरमावाहयामि. यादस्मृतिमावाहयामि. वरुणाय नमः. वरुणस्येदमासनम्.
वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि एतेभ्योस्तरात्र्याभरण उपपीठपुष्पगन्धदोपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थेनं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धं शुद्धं सर्वमङ्गलदायिन करिष्यमाणसकर्मणा निर्विघ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं ज्याप्तिं सङ्केतं पुष्परथवाहनं पूर्वाषाढोद्धं देवं दक्षिणाङ्कमच्चेत् आग्नेयोस्माद्दामेत्वाश्चे दातुं मेतोत्सम्भो वैराजन्ते सुतनिधत्तां वृष्यां दिशोपदानाम्नादि यामे सुस्तान् दन्तान् दातु ओं भूः पद्माकर्णिले सक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्तत्नीं सूत्रतीमावाहयामि वामे ज्यामावाहयामि तत्तत्नीस्तक्सेन सेधमासनं विसक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विसक्सेन स्मृता राजा भगवान् सर्वकरुणा तस्मान् ज्ञानं वासेता कर्मणान् विघ्नशान्ते आरम्भे करुणान् पुष्टे विज्ञानान् प्रसमाप्य कुर्यात् स्वर्भारस्य सक्सेन स्वपूजनं भगवद्प्रज्ञातः पुण्यः पुण्यां वाचयिष्ये ओं वाचतां सपुण्याहं करोमि कुरुष्वास्तप्रोक्षितमस्तु प्रजापतिप्रियतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घराणि शाम्यन्तु वापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घराणि शाम्यन्तु वापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घराणि शाम्यन्तु वापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुचक्रमे त्रयधानदेवतौ समूढमस्वागुं सुरे त्रीणिपदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसतेतो वृतानि वससि इन्द्रस्य सखाः तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षरातलं तद्विप्रासो पुण्यवोचार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा सरस्य प्रेम सुदे द्रविणोदा वीरविदेषण्णा द्रविणोधाराः स्थितिर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कर्वितोपविशं यदा वै सूर्यपतयति नक्षत्रं नयति यावत् तत् सूर्यागच्छेति तद्धेन्यं पश्येति तावत् गुरुदेत्कार्ये स्यात् पुण्याः एव गुरुते ओं भूः तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिला परिभेषणा श्रोतन्त्रं शान्ततं सपुण्यावाचरुणि पुण्यां ब्रन्तो अब्रन्तो पुण्यां करुणोऽस्तु करुण पुण्यां ब्रन्तो अब्रन्तो पुण्यां करुणोऽस्तु करुणा पुण्यां ब्रन्तो अब्रन्तो पुण्यां करुणोऽस्तु स्वस्तिरिन्द्रोर्धस्वास्नः पूषा श्वेदाः स्वस्तिनस्तार्क्ष्वरिष्णेमि स्वस्तिनो बृहस्पतिर्ददातु ओं भूतिपुरोत्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिला प्रतिवेशना श्रोतन्त्रं शान्ततं सपुण्यावाचरुणि स्वस्तिं ब्रवन्तो अब्रन्तो करुणे स्वस्ति करुण स्वस्तिं ब्रवन्तो अब्रन्तो करुणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तो अब्रन्तो करुणे स्वस्ति वृद्ध्यास्मव्यनं स्वां सद्यां तन्देवं मित्रदेनोऽस्तु अनुराधान् हविषा वर्धयन्तः सञ्जीवं सदस्वीराः ओं भूतिपुरोत्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिला प्रतिवेशना श्रोतन्त्रं शान्ततं सपुण्यावाचरुणि वृद्धिं ब्रवन्तो अब्रन्तो कर्मरुद्धतां कर्मवृद्धिं ब्रवन्तो अब्रन्तो कर्मरुद्धतां कर्मवृद्धिं ब्रवन्तो अब्रन्तो कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्ठामय भोस्थान उज्जेदादनां हेरणाय चक्षे योपस्वतमर्थस्तस्य भार्यतेनावश्तिर्मात्रः तस्मार्गमाभोश्चक्ष्या जन्मता आपो जनेयथा जनः हिरण्यवर्णाश्च पावकायाश्च जातः कस्य भोजाश्चन्द्रः अग्निया गर्भं दद्रे विरूपास्तान् आपसकृत्यो न भवन्तु पवमानस्वर्जनः पवित्रेण विचर्षिणि यः पोता समनात्मा पठन्तमादेव जनाः पठन्तमनवो धिया पठन्त विश्वायुवः जातवेदः पवित्रवति पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कदगुम्रणु यत्ते पवित्रमक्षसि अग्ने वेदमन्तरा ब्रह्मतेन पुनीमहे भाभ्यान् दिवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदे देव्यागाहादि यस्यै बह्वे स्तनमा पितपृष्टाः ते आमदन्तः सतमार्जेषु वयग्गुस्यां पतिहरीणां वैश्वानुरोरसभिर्मापनातु वातः प्राणेने शिरोमि अभूः द्यावापद्वीपैसापयोभिः ऋतापरियज्ञे मापनीतां बृहद्भिस्वितस्विः वरिष्ठैर्देवन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनता येनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषभिः संवृतं सर्वगं समोतमश्नाति स्वैतं मातरिश्वना पावमानीर्यो अध्येति ऋषभिः संवृतं तस्मै सरस्वती दुहे क्षीरकं सत्पर्मदोदकं पावमानी स्वस्तेनीः सुदगाहि पयस्वतीः ऋषभिः संवृतवसः ब्राह्मणे समृतं येन देवाः पवित्रेण आत्मानं प्रदेशाः तेन सहस्रधारेण
पवमान्यः पुनन्दमां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदा वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमाप्नातु सोमस्वस्त्यावृणसमीक्षा यमो राजा प्रमणाभिः पुनात्मा जातवेदा मूर्जयन् त्वाप्नातु तच्छयोरावृणीमहे गाते यज्ञाय गाते यज्ञमते दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातभेषजं षण्णो स्ततिपदे षण्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्राच्याहान्ति देवार्तुजा मार्जयन्तां दक्षिणाजान्ति स्मसाः पितरः मार्जयन्तां प्रतीच्याहान्ति शीघ्रः पशवः मार्जयन्तां उदीच्यान्तिश्या भोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां यज्ञसंवत्सरो यज्ञमतिर्मार्जयन्ताम् अथो धराधरे नागेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रजानि यस्मान् स्वावेशोऽनमिव भवानः यत्ते महे प्रजन्नो शश्वत्सने दत्तपदे सन्तोष्पदे वास्तोष्पदे शक्मया सुखं सदाते सक्षीमहि शरण्या गातमत्याः आवक्षेमोदयोगे वृन्नो यूजं पातस्तस्तविस्सधानः अमीवः वास्तोष्पदे विश्वारूपाण्याभिषन् सखा सेवयेदिनः अनोरणीयान् महतो महीयानात्मा गुहाजान्नितो सजन्तोः तमः कदं वसति वीतशोको धातुः प्रसादान्मयिमानमीशं सप्तः प्राणाः प्रभवन्ति सप्ताः सप्ताच्च समितः सप्तजिह्वाः सप्त इमे लोकाय चरन्ति प्राणाः गुहास्यां निहिताः सप्त सप्ता अतः समुद्राग्रे यत्सर्वेत्सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयोरसाश्चतेनेषु भूततिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां वैश्वा मृगाणां वरुणान्मा सक्सेनान्मा पुनः पाद्याचं सर्प्यामि वरुणान्मा सक्सेना यथा वासा गुडोभारन्वेदयान् ताम्बूलं सर्प्यामि सुवर्णपुष्पक्षणान् स्वाप्यामि शोभनार्थं क्षेमाय पुनरागमनाय च
नमस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं प्रतिसर देवतापूजां च करिष्ये ओम षण्णो दत्तान्तोर्जत्तां स्वयं भरग्रीं तीं दाय नागराजमावाहयामि सहशेषमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमग्निं समर्पयामि इदमाचमं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरिः ओम स्वस्ति नः वेदामश्विनाभगः स्वस्ति देवेर्नरुणः स्वस्ति पूषां सर्वदातनः स्वस्ति द्यावाः पृथिवी चेतनाः स्वस्ति वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्ति स्वस्ति आदित्यासोः भवन्तनः विश्वे देवानोः अद्य स्वस्ति वैश्वानरो वसुरग्निः स्वस्ति देवाः वन्त्रिवः स्वस्ति स्वस्ति नः रुद्रः पात्वमसः स्वस्ति मित्रावरुणः स्वस्ति पथ्यरेवती स्वस्ति इन्द्रश्च अग्निश्च स्वस्ति नः इति कृधि स्वस्ति पन्थामनुतिरेम सूर्या चन्द्रमसामिव पुनः घ्नता जानता सङ्गमेमहि स्वस्ते नन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्सोनव वारुहेम अम्हों च माङ्गिरः सञ्जयं च स्वस्त्यात्रेयं मनसा साक्षं प्रेतपानिशरणं प्रपद्ये सुसंबाधे स्वयन्नोऽस्तु शुभगुं शुभम्
इदं विष्णुर्चक्रमे त्रेधाने देवतं तमोढमस्य भागं सरे विष्णुः सर्वेषामधिपतिः परमः पुराणः परो लोकानामैदो दात्मन् भवते भवाय रक्षाबन्धनसमूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु भयंकर श्रिये जात श्रिय आनिर्याय श्री अंबजो चरित्रिभ्यो दाति श्री अंबसानामृतत्वमायन् भवन्ति सत्या समिधां दद्रौः श्रीदेव्यै नमः रक्षाबन्धनसमूर्तोऽस्ति भवन्तो महान्तो निगृह्णन्तु सुमुहूर्तोऽस्तु विजेन्द्रः पुरयेतनस्तस्तदा भयङ्करः मेदिनी देवी वसुन्धरी स्यात् सदा देवी वासवी ब्रह्मवर्चः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः रक्षाबन्धनसमूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु स्वस्तदा विशस्पतिरुद्रहामतावसी ऋषेन्द्रः पुरयेतनस्तस्तदा भयङ्करः विष्णुर्मां रक्षत चक्रदोर्धन्दनः पूर्वकं शक्तिर्दक्षिणम् अपरङ्गदोदी जीर्णदगोदस्ताहादि वासुगिरन्तरे सुरेस्त्राः विघ्नो विघ्ना ईशो प्रसादादिन्द्रभयात् दुःखात् यमो वरुणो विक्रमात् कुबेरो त्वक्षार्थी सर्वाभ्य गुणाभ्यः सम्यक् मनसा सर्वे रक्षन्तु ओं भूः तिवरोत्यष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आघार होमकर्म ऋष्ये ओं ये तन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाह रुद्धांशं शुद्धाचैर्वाहान् मुक्तु मयि देवा द्रविणमाजन्तां मय्यातिरवतारामनिन्दपूर्वैरिष्टास्यां तन्वासुवीराः मह्ये जन्तुव्यानहव्याङ्गोत्सत्यां नृतम्यास्तु ये नामानिकाहं कथमर्चनाः जातवेद भुवनश्रेत अग्निमश्वत्था देव्यवागं समीगर्भाजने अन्व्योमि अभूः घृतः पदिको घृतयोन्रग्नि घृते समिद्धो घृतमस्यान्नम् आयुप्रियांग्म्रीमस्मादेहस्तदीदेनोद्रोणे अयदेन्मन्यस्वानवदेन्मन्यस्वासरस्तेन्मन्यस्वा देवसविता प्रसवा ब्रह्मज्ञानबुद्धसाध्वीमस्रज वेनावः सबुद्ध्यामासविष्टासश्चनमतस्वः ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यकमावाहयामि ब्रह्मस्येदमासनं सोमोधेनुगं सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावद्यतन्नागसुविषेजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रैवं यज्ञं यजमांशते ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्ष
यज्ञं देवतावध्यतनाग सबतेजमानोस्तु सप्तर्षीनागं सुधामित्रलगतत्रिमयज्ञमयमनुदेहि ओम प्रोक्ष पवित्रेस्त वैष्णव्येस्त अग्नेयेस्त वायुभूतेस्त विष्णोर्मनसा भूतेस्त अग्निस्वभावनेस्त परशरश पवित्रेस्त वैष्णव्यो देवसविधा प्रसव पुनः त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्मेराभो देवीरग्रे भोग्रे नेताग्रे अग्निमतिं दत्त युष्मानिन्द्रवनुत्तो जयजुषमिन्द्रनिध्वामृतो जय प्रोक्षदास्ता विष्णवे नमः विष्णोस्तु भवति देवेभ्यः विष्णोस्तु भवति श्रुतासि घृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्दस्वा ब्रह्मण्णवः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावध्यतन्नागस्तविष्टे यजमानोऽस्तु सप्तर्षीनागं सुतामित्रलगस्तत्रिवं यज्ञं यजमानच्छधेहि ओम प्रणय सोमाप प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावध्यतन्नागस्तविष्टे यजमानोऽस्तु सप्तर्षीनागं सुतामित्रलगस्तत्रिवं यज्ञं यजमानच्छधेहि ओम प्रणय वह प्रणयतु सवः प्रणयत्वापो देवी प्रणयानि यज्ञं सुखं साधयन्तनः इदं मदन्तेहि गतपुष्टापदागसहस्रपोषं यजमान्यञ्चति दक्षप्रदो ब्राह्मण तीर्थेन प्रजात्मावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोमावाहयामि सोमावाहयामि अग्निशोमावाहयामि प्रजात्मावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मरुतमावाहयामि रुद्राणावाहयामि अपस्पृश्य ओम श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षस्वामावाहयामि उपासनयज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आजवागे प्रजापतिष्ठनपान्द्राष्टनपाग्नेष्टनपा सोमाष्टनपाग्नेष्टनपामि सोमाष्टनपाग्नि सोमाहाभ्याष्टनपां प्रजापतिष्ठनपां ब्रह्मणेष्टनपा इन्द्राष्टनपामि वसुभ्योष्टनपां मरुद्भ्योष्टनपां रुद्रेभ्योष्टनपामि अपस्पृश्य ओम श्री महाविष्णवेष्टनपां मित्राष्टनपां वरुणाष्टनपामि आदित्येभ्योष्टनपां सभ्याष्टनपां पुष्णेष्टनपां कक्षाष्टनपामि कक्षदेवसोमाष्टनपामि औपासनयज्ञाष्टनपामि यज्ञदिष्वेभ्यो देवेभ्योष्टनिर्पामि सर्वदेवेभ्योष्टनिर्पामि आज्यं त्रिपुतिश्रियामि चरं त्रिपुतिश्रियामि अग्ने ज्योतिषि समितस्य स्वाहा अमृतं सुवारणमसि अन्तर्दमृक्षान्तरधारातयः प्रतिष्ठारक्षप्रतिष्ठारातयः चिक्पतिस्वाप्ना त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्मै स्वाहा वाक्पतिस्वाप्ना त्वच्छिद्रेण पवित्रेण त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्मै स्वाहा मूलाग्राभ्यां तस्पकेत्वा अध्यक्ष चरुभिः अक्षताद्गुरुभिरिमामे ज्ञतिराजेन ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेदसे नमः सोहसे नमः अविरप्रसे नमः पंक्तिरासे नमः सर्पणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः ऐतेन निस्वा नुतेन निस्वा सरस्तेन निस्वा देवतप्रसवा षष्टिशतसहस्राणि तमक्षमर्भदमानया ऐन्त्येत्मा आत्मा जातवेदस्तेनेद्वत्सवते जयत्वदयजास्मान् प्रजापशुब्रह्मोर्तेनान्नाद्येन अस्मिन् उपासनाकुण्डे ब्रह्मन् समुद्धम् आधास्य अधस्वासमेधे स्वाहा वायुयादाग्नेयान्तं प्रजापतये स्वाहा नित्यादेशानन्तम् इन्द्राय स्वाहा अग्नेये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याः स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपस्पृश्य ओम श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अस्यभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षे सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदिष्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा द्रव्याभिगार्या त्रिंसावित्र्याज्योति ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा एतेन मुखस्थाः हनुतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितः प्रासावीः ओम भूतिभुरक्तिष्ठायामस्यां श्रीनिवासस्वामिनः विवाहिगोत्सर्माङ्गम् आघार होमान्ते सर्वं तर्पयातृनाथ प्रास्तात् तमतो देवादिवैष्णवं मोक्षे ऐतेन मन्यस्वानुतेन मन्यस्वा सरस्तेन मन्यस्वा देवतपस्वा ओम मतो देवाहं विष्णुचक्रमे पृथिव्या सप्तसां विस्वाहा इदं विष्णुचक्रमे त्रेधानि देवतं समूढमस्वागं त्रे स्वाहा त्रीणि पदाचक्रमे विष्णुगोपादाभ्या धर्मान् धारयन् स्वाहा विष्णोः कर्माणि वसेतोः व्रतानि वससि इंद्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिव्यवचक्षरादग् स्वाहा तद्विप्रासो पुण्यवोचार्ध्रभागं तत्सविन्दते विष्णोर्यत्परमं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा ऐतेन मुखस्थाः हनुतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितः प्रासावीः आरा
నారాయణ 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 నీ నామమే గతీక నారాయణ నీ నామమే గతీక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతీక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతీక కోరికలు మాకు కొనసాగుటకు నారాయణ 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 పై పై ముందట భవజలధి పై పై ముందట భవజలధి దాపు వెనుక చింతాజలధి పై పై ముందట భవజలధి దాపు వెనుక చింతాజలధి చాపలము నడుమ సంసార జలధి చాపలము నడుమ సంసార జలధి ఏపయేది ఇవి తెగనీదుటకు చాపలము నడుమ సంసార జలధి తస్యాగ్నే భాజేవమాః మోదః ప్రమోద ఆనందః ముష్కయోర్నిదస్వః తృత్యైవ కామ్యస్తు తృప్యాణి దక్షిణానాం ప్రతిగృహే घृणा हि घृतवती सवितराधिपत्यैः पयसु तीरन्तिराशानोऽस्तु ध्रुवादिशां विष्णुपत्निघोरास्येषा साधो यामनोता बृहस्पतिर्मातरिस्रोतवायुः सन्धुवानावाता दिनो गृह्णन्तु इष्टं वो दिवो वरुणः पृथिव्या अस्येषाणां जगतो विष्णुपत्नी श्रोतस्मार्तादिकं कर्म निखिलं यनसूत्रं तस्मै समस्त वेदार्थ विदे विघ्नसे नमः श्रुतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्नवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्य परिशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमाणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कारमदव्यक्ताख्य सप्तावर्णीरावृते अस्मिन् महतिब्रह्माण्डे आधारशक्ति श्रीवराह कुर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सातल तलातल सप्तपातालाक्ष सप्तलोकानाम् ऊर्ध्वभागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षड्लोकानाम् अधोभागे महानारायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्ड सुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षावती सिन्धुमती गन्धवत्तिलकावती शोवती इत्यष्टदेवपुरी विराजिते इन्द्राग्नि यवनिर्ति वरुणवायु कुबेरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकजलवलयिते लवणेक्षुसुरासर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षक्रौञ्च सगनान्वलि पुष्करागाख्य सप्तद्वीपद्वीपते माहेन्द्रमले सह्यदृक्तमदृक्तमद्विन्द्यपर्यात्राख्य सप्तकुलपर्वतविराजिते भारतकिंपुरुषहारी लावृतभद्राश्वकेतुकमालकरमणक कुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 कोटि योजना विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे
श्री आदिवराहक्षेत्रे मम अनेकजन्मसु हे जन्मनि च एतत्क्षणपर्यन्तं बाल्ययौवनकौमारवार्धिकेषु रहस्यप्रकाशे च आवृत्त अनावृत्तमहापातकादि समस्तदुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितदामः सङ्घातपकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तलैश्वर्यमण्डलपर्यन्तं कृतराशेर्वर्षसहस्रावसाने एकैकतिलापकर्षक्रमेण सर्वराष्ट्रपकरसंहितकाले श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणिकुत अग्निष्टोम अतिराप्ताप्तोर्जाम शान्तवनवाजपेयपौण्डरिकाश्वमेधादि शतकृतपुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्धर्थं परव्यूहवन्तर्यामित्यावतारस्वरूपरुणैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टादियुक्तगुह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याण गुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्वित भारद्वाजगोत्रोद्भवस्य परव्यूहवन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणोर्नप्त्रीम् आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशादि उत्पत्तिस्थितिलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्वित भारद्वाजगोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गिरस बारहस्पत्य भारद्वाज त्रयार्षेयप्रवरान्वित भारद्वाजगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यदिव्याद्भुत नित्ययौवन स्वभावलावण्य तेजो रत्नाकराय अखिलशाखाध्यायिनो श्रवणनक्षत्रे मकररासु जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजुस्सामधर्वण सकलवेदाध्यायिनीं भार्गवच्यवनाप्नुवान और्व वैदुलपञ्चार्षे पुराणित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेवित पादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीम् अनन्तगुणात्मिकां भृगोसङ्कल्पतनयां भार्गवीम् उत्तरफल्गुनीनक्षत्रे कन्यारासु जातायां श्रीदेवी नाम्नीम् इमां कन्यां वृणीध्वमे दास्यामि ऋग्यजुस्सामधर्मण सकलवेदाध्यायिनीं काश्यप आवत्सार नैध्रवत्र्यार्षे पुराणित काश्यपगोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेवित पादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं कश्यपप्रजापतेः सङ्कल्पतनयां काश्यपीं रेवतीनक्षत्रे मीनरासु जातायां श्रीभूदेवी नाम्नीम् इमां कन्यां ऋणीध्वमे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैरुदां दास्यां विष्णवे तुभ्यं ब्रह्मलोकं जिगीर्ष्या सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रयच्छामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा साड्गुण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तु महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु।
प्रजापतिस्तमगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथ सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेदपश्यत सौभाग्यमत्वै दत्त्वायाधास्तं विपरेतन श्रिय जातश्रियानर्याय श्रियम्बजो चरितृभ्यो दाति श्रियम्बसानामृतत्तमाजन् भवन्ति सत्या समिधां दद्रौः माङ्गल्यं तन्तनानेन लोकरक्षणहेतवे कण्ठे भद्रामिषभगे रक्षत्वं भुवनत्रयं श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तु महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्त्वमगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथ सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेदपश्यत सौभाग्यमत्वै तत्त्वायाधास्तं विपरेतन मेधिनी देवी वसुन्धरा स्यात् सदा देवी वासुकी ब्रह्मवर्चः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु చూచి చూచి మీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి మీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా तदेकं राजा वरुणमनधाम धेगु स्त्रीपुत्रमनोरधात् स्वाहा मामग्निस्त्राताङ्गारभत्यप्रजामचतुर्मुत्पाशात् तदेकं राजा वरुणमनधाम धेगु स्त्रीपुत्रमनोरधात् स्वाहा एवं मे पुण्यस्देवत्वाजं दयात्वं वस्त्राधिके स्वाहा तत्त्वाजां ब्रह्मणामतमानस्ताशाः स्तेजमानमभिर्भिः अहेडमानवर्णेः बोद्धर्षं समान आयुः प्रमोषे स्वाहा तन्नोऽग्ने वर्णस्य विद्वान् देवस्य डवयाश्रेष्ठाः यजुष्ठो मण्डितमस्सोहिजानं विश्वात्वेषां च प्रमुत्य स्वाहा तत्तन्नोऽग्ने मभूति नेतुस्वास्याप्सोऽभिष्टौ अभयक्षणो वर्णमृदानो वेहेन्द्रिं सहो नेतु स्वाहा तमग्ने अयास्यासन्मन्सायतः अयासन् हव्यमुषेयानो देवे जगु स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वाहा ॐ भूर्भुवस्वाहा ऐते नमः नमते नमः सरस्ते नमः देवदत्तप्रासाभिः ॐ भूतिविरक्तिष्ठायामस्यां श्रीनिवासस्वामिनो वैवाहि गोचकर्माङ्गं लाजहोमं होष्ये ऐते नमः निस्वानमते नमः निस्वा सरस्ते नमः निस्वा देवसवितप्पस्वा इमां लाजानि आज्यमभिहार्य इमां लाजान् नाउपामे समृद्धिकरणान् मम तुभ्यन्त संवरणां सदग्निरणमन्यतां यन्नारिबब्रूते अग्नौ लाजान् अपन्ति दीर्घायुरस्तुरेपतिरेदन्तां ज्ञातयो मम स्वाहा
उदाजसा स्वायशोदोहदे नागमृतेनोत्तर्जन्यस्य सुष्मेणो दस्तामदागम् अनु विश्वावदत्वयाव्यं धारावदन्या इव अतिगाहे महेतिशः इमां राजानोपामि समृद्धिकरणान् मम तुभ्यन्तु संवरणां सदग्निरणमन्यताम् यन्नार्बब्रूते अग्नौ राजानोपन्ति दीर्घायुरस्तरेवतिरेदन्ताज्ञातयो मम स्वाहा उदायसा स्वायशोदोहदे नागमृतेनोत्तर्जन्यस्य सुष्मेण दस्तामदागम् अनु विश्वावदत्वयाव्यं धारावदन्या इव अतिगाहे महेतिशः इमां राजानोपामि समृद्धिकरणान् मम तुभ्यन्तु संवरणां सदग्निरणमन्यताम् यन्नार्यबब्रूते अग्नौ राजानोपन्ति दीर्घायुरस्तरेवतिरेदन्ताज्ञातयो मम स्वाहा उदायसा स्वायशोदोहदे नागमृतेनोत्तर्जन्यस्य सुष्मेण दस्तामदागम् अनु विश्वावदत्वयाव्यं धारावदन्या इव अतिगाहे महेतिशः ओम स्वाहा ओम भूर्भुवः स्वाहा तेन मगस्ताः देवदत्तप्रासावीः ओम भूतिवृत्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं राजहमान्ते सर्वं त्रिभुजातनाथ प्रयास्तान् ततो देवादिविष्णुं भूष्ये ऐतेन मनस्वाहा दिवतप्सवा ओम मतो देवावन्तरतो विष्णुचक्रमे दिव्या सप्तां विस्वाहा इदं विष्णुचक्रमे त्रिधानि देवतं समोढमस्वां श्रेय स्वाहा त्रीणि पदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि प्रसिद्धोः प्रधानस्य इन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिव्यवचक्षरातग् स्वाहा तद्विप्रासो पञ्चवोचार्ध्रभागं दत्सविन्दते विष्णोर्यत्परं पदग् स्वाहा ओम भूस्वाहा ओम भूस्वाहा ओम सुस्वाहा ओम भूर्भुवः ऐतेन मगस्ताः सरस्तेन मगस्ताः देवसवितप्रासावीः ओम भूतिवृत्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलतं पृष्ठातन्त्रङ्गरिष्ये तेन मनिस्वा सरस्तेन मनिस्वा देवदप्सवा यदस्य कर्मणोतिरितं ज्ञानमेहाक्रमग्निसृष्टार्थं करोतु स्वाहा अग्ने सृष्टगते स्वतावतेन कामानः समुद्रित्रे स्वाहा अग्ने स्वाहा अग्ने नदाय स्वाहा अग्ने नवदे स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानाष्टं देवतमस्मै स्वाहा अग्ने सृष्टगते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा यन्मात्मनः मिन्दाभूतग्निस्तुतनरः जातवेदाभिषिच्य स्वाहा पुनरग्निश्चक्षुरात् पुरेन्द्र बृहस्पति पुनर्म्याश्वाजं चक्षात्मक्षो स्वाहा इष्टेभ्यः स्वाहा वचनिष्ठेभ्यः स्वाहा भेषन्दुष्टे स्वाहा निष्कृत्ते स्वाहा द्योराध्ये स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्धे स्वाहा समृद्धे स्वाहा सरसमृद्धे स्वाहा आश्रायुतमत्याश्रायुतमषट्कृतमतिनोक्तञ्चेग्ने अतिरिक्तं कर्मणो यच्छेनमग्नपर्वान् पुण्यतिकल्पेन स्वाहा कृतात् देवान् स्वाहा यथो शशधीमे स्वाहा समिदस्तेजस्तेजमयदे स्वाहा यमसधीमे त्यर्मबाय स्वाहा सुरधीमे जक्षुमेबाय स्वाहा सोमसधीमे चित्तमे बाय स्वाहा वायोधीमे प्राणान्मे बाय स्वाहा ब्रह्मणोधीमे बुद्धिमे बाय स्वाहा सप्तते अग्नि समिद सप्तविभा सप्त सप्ताम प्रियाणि सप्तहोत्रा सप्तात्वायन्ति सप्तयोनिरावृण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं पृथिवीभुक्तं वोषधि वनस्पतिगन्धर्वास्य च भुक्तम् अग्निर्जीर्णं वेद जीर्णं देवजीर्णं पृथिवीजीर्णं वोषधि वनस्पतिगन्धर्वास्य च जीर्णग् स्वाहा समन्तां भविषाउतेन समादित्यैर्वसुभिस्समृद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते अग्ने समिद सप्तविह्वा सप्तदश सप्ताम प्रियाणि सप्तहोत्रा सप्तधात्वायन्ति सप्तयोनिरावृणस्वागतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो देवस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां वशुन्दराश्री ज्योत्यन्तां दक्षप्रदा महाप्रदामः साक्ष्यमस्तत्रिप्यन्तां तेन मगस्तानुतेनमगस्तास्तेनमगस्तादेवप्रासाभिः पवित्रमसि पवित्रं मे भूया स्वाहा पूर्णमसि पूर्णं मे भूया स्वाहा सत्सन्मे भूया स्वाहा राचाः देवार्पिता मार्जयन्तां सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष्य आप्यायन्त्वामिति जुहोति आप्यायन्त्वा मा पवोषदेवमृतां वृषदेश्च दिवं गच्छ ततो न वृष्टिमेर्य स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः
आदित्यस्सोमो नमः त्रियायुषं जमदग्नेः कच्छवस्त्रियायुषं तद्देवानां त्रियायुषं तन्मे त्रियायुषं दीर्घायुत्वाज बलाज शताज शतं च वर्तते त्रियायुषम् दीर्घायुत्वाय बलाय शताय सदंच वर्षे त्रियायुषम् आपोहिष्टामयो भवस्तान ऊर्जे साधना महेरणा इतिर्यो मातरः तस्मारङ्गमावो शिक्ष्याय जनुधा आपो जनेधा जनः यत्तेऽग्ने देयस्वेनाहं देयस्वे भूयासमित्यग्ने वर्चस्वेनाहं वर्चस्वे भूयासं मयि मेधा मयि प्रिया मयि यज्ञस्तेजो दातु मयि मेधा मयि प्रिया मयि इन्द्रियेन्द्रियं ददातु मयि मेधा मयि प्रिया मयि सूर्योद्भ्राजो दातु योक्षसूर्यन्द्रिये उदगान् मातो नमः समाभ्रवरोहिदाक्षसूर्यो विसन्मसाप्नातु ओं च मे सदश्च मे ज्ञपते नमश्च यत्ते हेण्यनं तस्मै दृप्तं तस्मै ते नमः बालकदम्बा च दम्बा सते नम्बा पुष्पे नम्बा होत्रे नम्बरतारभाग्ये जातवेचे भुगान् पञ्चरितवो नमः कायेन वाचां दीर्वारुद्यात्मनवा प्रतिस्वभावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः यथा स्थानं प्रवेशयामि अग्निपुरुषाय नमः आज्योपहारं निवेदयामि अग्निपुरुषाय नमः आज्योपहारं निवेदयामि शिरोपहारं निवेदयामि अग्निम् आदित्यां प्रवेशामि सर्वं श्रीभूनिलासमे श्रीनिवासार्पणमस्तु।
తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.